नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं गरुड़ महापुराणस्य विषये आलोचनां करिष्यामः। इदं गरुड़ महापुराणं महर्षिः व्यासदेवः एव अरचयत्। गरुड़ महापुराणं गरुड़कल्पे गरुड़ः अकथयत्। मत्स्य महापुराणानुसारं गरुड़ महापुराणस्य वक्ता भगवद्विष्णुः भवति। गरुड़ महापुराणे 18,000 इत्युक्ते 18,000 श्लोकाः सन्ति। नारदीय महापुराणानुसारं गरुड़ महापुराणस्य वक्ता श्रोतारौ विष्णु गरुडौ आस्ताम्। नारदीय महापुराणानुसारं गरुड़ महापुराणे 19,000 इत्युक्ते 19,000 श्लोकाः सन्ति। गरुड़ महापुराणस्य द्वौ भागौ स्तः, यथा पूर्वभागः अनन्तरम् उत्तरभागः इति। गरुड़ महापुराणस्य पूर्वभागे 29 उत्तरं 200 इत्युक्ते 229 अध्यायाः सन्ति। गरुड़ महापुराणस्य उत्तरभागे 35 इत्युक्ते 35 अध्यायाः सन्ति। गरुड़ महापुराणस्य उत्तरभागस्य इत्युक्ते उत्तरखण्डस्य नाम प्रेतकल्पः भवति। यथा अथास्यैवोत्तरः खण्डः प्रेतकल्पः प्ररोदितः। गरुड़ पुराणम् उत्तरखण्ड 1-1। पुराणानाम् उपक्रमः गरुड़ महापुराणे पूर्वखण्डे विद्यते। विष्णु सहस्रनाम गरुड़ महापुराणे पूर्वखण्डे अस्ति। सूर्य दुर्गा पूजन विधिः गरुड़ महापुराणे पूर्वखण्डे आलोचितः। गैया महात्म्यं गरुड़ महापुराणे पूर्वखण्डे आलोचितम्। रामायण हरिवंश महाभारतादयः एते त्रयः विषयाः गरुड़ महापुराणे आलोचिताः सन्ति। गीतासारः गरुड़ महापुराणे पूर्वखण्डे आलोचिताः। नीतिसारः गरुड़ महापुराणे पूर्वखण्डे वर्णिताः अस्ति। वैश्वदेव यज्ञः गरुड़ महापुराणे पूर्वखण्डे विमृष्टः वर्तते। निवृत्तरागस्य गृहं तपोवनम् इति अयं श्लोकः गरुड़ महापुराणे वर्तते। गरुड़ पुराणं 113-9। नद्यश्च नार्यश्च समस्वभावाः अयं श्लोकः गरुड़ महापुराणे अपि वर्तते। गरुड़ पुराणं 109-38। यमलोक मार्गगमनं गरुड़ महापुराणे उत्तरखण्डे प्रेतकल्पे अस्ति। वृषोत्सर्गः गरुड़ महापुराणे उत्तरखण्डे
उत्तरखंडे प्रेतकल्पे आलोचिताः। संस्कृत पुराण वाङ्मये पौराणिककोशः गरुड़ पुराणं भवति। हाजरा महोदयस्य मते गरुड़ महापुराणस्य रचनास्थानस्य नाम मिथिलादेश इत्युक्ते बिहारदेशः भवति। गरुड़ महापुराणस्य रचनाकालः विक्रमपूर्व नवम शताब्दी भवति। गरुड़ महापुराणे यः आयुर्वेद विचारः व्यासेन कृतः स च आयुर्वेद विचारः वाग्भट्टस्य अष्टांग हृदयाधारेण विहितः। वाग्भट्टस्य कालः विक्रमपूर्वाष्टम शताब्दी भवति। गरुड़ महापुराणस्य अन्य नाम तार्क्ष्य महापुराणम अथवा तार्क्ष्य पुराणम भवति। गरुड़ महापुराणम तार्क्ष्य पुराणम भवति इति बल्लालसेनः दानसागर इत्यस्मिन्नेव ग्रन्थे अवदत्। गरुड़ महापुराणस्य अन्य नाम तार्क्ष्य पुराणम भवति इत्ययं विषयः दानसागरे उल्लिखितः अस्ति। भोजराजः स्वमुक्तिकल्पतरु इत्यस्मिन् ग्रन्थे गरुड़ महापुराणस्य श्लोकान् उदाहरत्। अपरिचित इति तमिळ तेलुगु हिंदी भाषासु यदेव चलचित्रं रचितं वर्तते तस्य चलचित्रस्य कथा गरुड़ पुराणात् एव आनीता अस्ति। इत्युक्ते गरुड़ पुराणाधारेण गरुड़ महापुराणाधारेण अपरिचित इति चलचित्रस्य निर्माणम् अभवत्। पौराणिककोश नाम्ना इदं गरुड़ महापुराणम् अपि सर्वत्र प्रसिद्धिं प्राप्नोति। अद्य गरुड़ महापुराणस्य विषये वयम् आलोचनां कृतवन्तः। श्वः मत्स्य महापुराणस्य विषये आलोचनां करिष्यामः। अस्मात् सर्वेभ्यः धन्यवादाः। नमो नमः।